हरिः ओम् नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य 44तमं दिनम्। अस्तु, अत्र गतकक्ष्यायां वयं श्लोकद्वयं वयं दृष्टवन्तः। अविनाशि तु तद्विद्धि येन सर्वमिदं ततं विनाशम् अव्ययस्यास्य न कश्चित् कर्तुम् अर्हति। सो एतद् पुनः आत्मनः विवरणमेव अत्रापि दीयते। अत्र सा आत्मा अथवा तद् यद् अस्माभिः सद् इति उच्यते, तद् ब्रह्मस्वरूपं, तत् सद्भावः, तत्तु अविनाशि विनाशरहितं वर्तते। तथा आत्मा सर्वगतः इत्यपि अस्माभिः ज्ञातं। सो वी आर् लर्निङ्ग् प्रापर्टीस् आफ् आर् क्यारेक्टरिस्टिक्स् आफ् आत्मा। सो तथा अत्र किम् उच्यते, आत्मा सर्वगतः इति उच्यते। सर्वत्र आत्मा व्याप्नोति इति तत्र भावः। पुनः तत्र आत्मा विनाशरहितः इत्यपि पूर्वं दृष्टम्। इदानीं विनाशं, तस्य विनाशं तु केनापि कर्तुं न शक्यते। अतः पुनः अत्र व्याख्याने ईश्वरो अपि आत्मनः विनाशं कर्तुं न शक्नुयात् इति तत्र भावः। पुनः अत्र अन्तवन्त इमे देहाः नित्यस्य उक्ताः शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत। पुनः इमे देहाः अन्तवन्तः, देहस्य अन्तः इत्युक्ते देहस्य नाशः भवति, नाशः अस्ति एव, परन्तु शरीरिणः इत्युक्ते आत्मनः नाशः न भवति। आत्मा नित्यः इति अत्र उपस्थाप्यते। पुनः ततः परं तस्य तादृशस्य इत्यस्य आत्मनः, अनाशिनः आत्मनः, अप्रमेयस्य आत्मनः इमे देहाः अन्तवन्तः सन्ति इति तत्र अन्वयः। परन्तु पुनः आत्मा नित्यः अस्ति, आत्मा अनाशी अस्ति, तथा आत्मा अप्रमेयः अस्ति इति तत्र प्रस्थापितं। पुनः आत्मा अप्रमेयः इति चेत् पुनः अनात्मा प्रमेयः इति उच्यते। तत्र प्रमेयशब्देन इन्द्रियैः ग्रहीतुं शक्यते इति प्रमेयं, यत् ग्रहीतुं न शक्यते तद् अप्रमेयम्। अतः अत्र आत्मा तु अप्रमेयः वर्तते इति उच्यते। अतः त्वं उत्थाय युद्धं कुरु इति तत्र उच्यते अग्रे, तस्मात् युध्यस्व भारत इति। इदानीम् अत्र किञ्चित् अस्माभिः, मया तत्र पूर्वं चर्चां कर्तुं विस्मृतवान्। अन्तवन्त इमे देहाः नित्यस्य उक्ताः इत्यत्र उक्ताः इत्यत्र केन उक्ताः इति प्रश्नः भवति। इमे देहाः अन्तवन्तः इति उक्तं, केन उक्तम् इति पृच्छामः चेत् तत्र शास्त्रे पुनः वेदेषु तद् उक्तं वर्तते इति तत्र तात्पर्यम्। So to indicate that this is not the Krishna's vachanam, though it is actually told by Krishna, just to say that this particular Atma Jnana exists before even Krishna's arrival. So just to indicate that Ukta Shabdasya Prayogah Kritah Yatah Krishnasya Purvamapi आत्मज्ञानतत्त्वं तु आसीत् एव, तत्तु वेदात् आगतम् इति ज्ञापयितुं तत्र उक्तशब्दः प्रयुक्तः इति ज्ञातव्यम्। पुनः तत्र अप्रमेय इति अस्माभिः उक्तम्। अत्र प्रश्नः स्यात्, केनापि कथमपि तत्र आत्मनः प्रमाणं कर्तुं न शक्यते इति उक्तं, तर्हि तत्र शास्त्रं कथं तत्र आत्मज्ञानं बोधयति इति प्रश्नः स्यात्। यदि आत्मनः प्रमाणमेव न शक्यते इति स्वीकुर्मः चेत् तर्हि आत्मबोधः कथं जायते? So if you say one cannot be measured, one cannot be described, then how Shastra can, the Vedanta Shastra or Veda or Upanishad can describe the Atma? So the moment the Veda or Upanishad can describe something, then it is not a prameya, it is a prameya, right? So, and we say that Veda and Upanishad, they describe the Atma Jnanam. So that katham tad bhavati. So hope you are able to get the question. So the prameyaha iti aprameyaha means kenapi kathamapi vaktum na shakyate vivrunottum api na shakyate ityeva tatra arthaha.
तर्हि शास्त्रं कथम् आत्मज्ञानं बोधयति? आत्मनः विवरणं विना कथम् आत्मज्ञानस्य बोधं करोति शास्त्रम् इति प्रश्नः। अस्तु, शास्त्रं तु अन्त्यं प्रमाणम्। अतः धर्माद्यारोपणमात्रनिवर्तकत्वेन प्रमाणत्वम् आत्मनः प्रतिपद्यते, न तु अज्ञातार्थज्ञापकत्वेन. So it is just that whatever is covering over Atma and hiding the Atma, Atmajnanam, the Shastram is actually removing those which is actually covering the Atma. So it is not actually describing what is Atma. It is actually removing all the coverings over the Atma. So once all the things are removed, then the Atma is Swayam Prakashitaha Bhavati. So Tadeva Atra Uchyate. So Shastram doesn't describe because it's Aprameya. It doesn't describe, but how Shastram describes is because by removing all the Adhyaropanam, Adhyaropana Matra Nivartakatvena Pramanatvam Bhavati Atmanaha. So by removing all the things which is hiding Atma, the Atma becomes it becomes Swayam Prakashitaha Bhavati Atma iti tatra tatparya. So why this is said? Kimartham itikte Shastram tu antyam pramanam. So if you have any questions or anything, we finally refer to Shastram. We actually refer to our Indriyams. Then if you have some question, finally the final point to refer is always the Shastram. That is, Shastram is antyam pramanam. And then how can you say the Shastram is pramanam? Because Atma is aprameya. Then that's where this comes in. And again, अस्माभिः पूर्वम् उदाहरणमेकं दृष्टं। किमर्थम् इत्युक्ते नित्य अनित्य विषये तथा सदसत् विचारे च रज्जुसर्पयोः उदाहरणम् अस्माभिः दृष्टं। यावत्पर्यन्तं तत्र रज्जुज्ञानं न भवति तावत्पर्यन्तं तत्र सर्पः एव दृश्यते। यदि रज्जुज्ञानं तत्र भवति तर्हि तत्र सर्पः न दृश्यते, ततः आरभ्य रज्जुः एव तत्र दृश्यते इति अस्माभिः उदाहरणत्वेन दृष्टम्। परन्तु अत्र पश्यामः चेत् भिन्नम् उदाहरणं दीयते। तद् उदाहरणं सामान्य सद् असद् विचारे उच्यते, परन्तु अत्र कीदृश उदाहरणम् उच्यते इति ज्ञातव्यम्। अत्र सो दिस् इस् नाट् फ्रम् द प्रीवियस् क्लास्, इट्स् बिफोर् दट्, नासतो विद्यते भावः। सो त्वमपि तत्त्वदर्शिनां दृष्टिमाश्रित्य शोकं मोहं च हित्वा शीतोष्णादीनि नियतानियतरूपाणि द्वन्द्वानि विकारः अयम् असन् एव मरीचिजलवत् मिथ्या अवभासते इति मनसि निश्चित्य तितिक्षस्व इति अभिप्रायः इति उच्यते. So you also think that all Shita and Ushna, they are all the vikaras of something else. They are not the permanent eternal things. So you don't need to believe them and you just get up and fight. So that's the tatparyam atra. Atra udaharanam kim diyate? Marichi jalavat iti uchyate. अस्माभिः उदाहरणं किं दृष्टं? रज्जु सर्पयोः उदाहरणं दृष्टं। तत् युज्यते यावत्पर्यन्तं तत्र शास्त्रज्ञान अवगमनार्थं तत्र युज्यते। अत्र मरीचिजलवत् इति किमर्थम् उच्यते? अत्र मरीचि स्थाने जलं यद् दृश्यते वस्तुतः तत् जलं नास्ति, परन्तु जलवत् एव दृश्यते तत्र। परन्तु यदा जलं नास्ति इति ज्ञानं भवति ततः परमपि तत्र जलमेव दृश्यते, अवगम्यते इति मन्ये। रज्जुसर्पयोः उदाहरणे यदा रज्जुज्ञानं भवति ततः परं सर्पः न दृश्यते, परन्तु अत्र मरीचिजलवत् इत्यत्र यदा तद् जलं नास्ति, तद् मिथ्या इति ज्ञायते, ततः परमपि तद् जलमेव दृश्यते, परन्तु अस्माकं बुद्धौ तद् जलं नास्ति, सा मिथ्या इति अवगम्यते। तथैव यद्यपि अत्र सत् स्वरूपम् अस्माभिः अवगम्यते, ततः परम् एतत् सर्वमपि तथैव तिष्ठति। शोकः मोहः पुनः अस्मान् परितः सर्वाणि वस्तूनि तथैव भवन्ति एव, परन्तु मरीचिजलवत् यत्र यथा जलं ज्ञानात् परमपि जलं तथैव तिष्ठति, केवलं बुद्धिपरिणामः एव जायते, तथैव अत्रापि अस्मिन् लोके अपि सर्वाणि वस्तूनि तथैव भवन्ति आत्मज्ञानात् परमपि, परन्तु तानि सर्वाणि तथैव भवन्ति, अतः तत्र शोकः वा मोहः वा न करणीयः इति तत्र बुद्धिविपरिणामः एव तत्र करणीयः इति तत्र तात्पर्यम्. So to indicate that the example is given this way. So
if you take rope and snake, and you can say the moment I realize it's not snake, I cannot see snake there. But the Atma Jnanam is not like that. The moment you realize Atma Jnana, everything will still be there. You will see all the objects, you will have all the feelings and everything, you will still have them. But it is just a Marichi Jalam. So, Tatha Avagantabhyam. So, so this is what I wanted to cover from the previous ones. द्वितीयाध्यायस्य 19 श्लोकः य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतः नायं हन्ति न हन्यते अत्र पदच्छेदः यः एनं वेत्ति हन्तारं यः च एनं मन्यते हतम् उभौ तौ न विजानीतः न अयं हन्ति न हन्यते अत्र य एनम् इत्यत्र विसर्गस्य लोपः एनं वेत्ति अनुस्वारसन्धिः अन्तारं यः पुनः अनुस्वारसन्धिः यश्चैनं तत्र यश्च तत्र विसर्गस्य सत्त्वे पुनः श्चुत्वं पुनः चैनम् इत्यत्र वृद्धिसन्धिः पुनः एनं मन्यते तत्र पुनः अनुस्वारसन्धिः अग्रे उभौ तौ न विजानीतो नायं विजानीतो नायं तत्र पुनः विसर्गस्य उत्त्वे पुनः गुणसन्धिः भवति विजानीतो नायम् इति नायं तत्र पुनः सवर्णदीर्घसन्धिः नायं हन्ति न हन्यते अस्तु अत्र पदपरिचयं पश्यामः चेत् अत्र एनम् इत्येतत्तु एतम् इति अर्थः एतम् इत्यस्मिन् अर्थे एनम् इति शब्दः पुनः वेत्ति इत्येतद् विद् धातोः लट्लकाररूपं तन्नाम जानाति इति तत्र अर्थः पुनः हन्तारम् एतद् हननक्रियां यः करोति सः हन्ता हन्तृ इति प्रातिपदिकं तस्य द्वितीया एकवचने हन्तारम् इति रूपम् पुनः एनं मन्यते हतं पुनः हतं ज्ञायते किं हण् धातोः तान्तं रूपं हतम् इति उभौ तौ न विजानीतः विजानीतः विजानाति विजानीतः विजानन्ति रूपाणि पुनः न अयम् एषः इति अर्थः हन्ति न हन्यते हन्ति इति कर्तरि लट् हन्यते इति कर्मणि लट् अस्तु एतद् अवगतमिति मन्ये इदानीम् अन्वयम् इति पश्यामश्चेत् यः एनं हन्तारं वेत्ति यः च एनं हतं मन्यते तौ उभौ न विजानीतः यतः अयं न हन्ति न हन्यते अत्र अयम् इत्यनेन तत्र आत्मा इति उच्यते पुनः अत्र एनम् इत्यनेन एतम् इति अर्थः एतं नाम कम् इति पृच्छामः चेत् अत्र आत्मानम् इत्येव तत्र अर्थः सो आत्मानं हन्तारं वेत्ति यः तथा आत्मानं हतं मन्यते यः तौ उभौ अपि न विजानीतः सो इदानीं पूर्णतया अन्वयं पश्यामः चेत् सो एनं हन्तारं वेत्ति यः एनं हन्तारं वेत्ति सो इफ् यू वांट टू मेक इट लिटिल सरल संस्कृतं यः एषः आत्मा हन्ता इति वेत्ति सो यः एषः आत्मा हन्ता इति जानाति यः च एनम् आत्मानं हतं मन्यते तन्नाम यः एषः आत्मा हतः इति मन्यते चिन्तयति तौ उभौ तौ कौ यः so one who thinks the atma is the killer and one who thinks the atma is killed so tau ubhau na vijanitah those two they don't know kim iti na janitah yatah ayam na hanti na hanyate because this is not killing this is not killed सत्र अयम् इत्यनेन आत्मा न हन्ति आत्मा न हन्यते इति उच्यते सवगम्यते इति मन्ये so it's a very simple straightforward one so there are two people or you can take one same or different people so one thinks
Atma is a killer. The other one thinks Atma is killed. And those two, they don't know that Atma doesn't kill or get killed. सरलः अर्थः अस्य श्लोकस्य। अत्र तात्पर्यं किम् इति पृच्छामश्चेत् अयम् आत्मा न हन्ति न हन्यते तन्नाम अयम् आत्मा हननक्रियां न करोति, पुनः अयम् आत्मा हननक्रियायाः कर्म अपि न भवति। It is not the karta, it is not the karma of ananakriya. अत्र उदाहरणार्थम् अत्र प्रसङ्गत्वात् तत्र हननक्रिया स्वीकृता वर्तते। वस्तुतः अत्र युद्धप्रसङ्गात् तत्र हननक्रिया भवति। वस्तुतः या कापि क्रिया भवतु तस्याः क्रियायाः अयम् आत्मा कर्ता अपि नास्ति कर्म अपि नास्ति इति तत्र तात्पर्यं। तन्नाम आत्मा अकर्ता आत्मा अभोक्ता इति उच्यते। So why it is abhokta? We'll talk about it later. So the final taatparyam of this shloka is Atma akarta, Atma abhokta iti uchyate. Abhokta means anubhavam yaha karoti athva yaha anubhavati saha bhokta. Atra हननक्रियायाः कर्मत्वेन आत्मा न अनुभवति इति कारणेन आत्मा अत्र अभोक्ता। अवगम्यते मन्ये। पुनः अनात्मा इति स्वीकुर्मः चेत् तस्य विपरीतं भवति। अनात्मा कर्ता भवति, अनात्मा भोक्ता भवति। So this is the final तात्पर्यम् of this shloka. अत्र किञ्चित् विचारणीयं भवति। अत्रैव प्रश्नः भवति। पूर्वमपि अस्माभिः दृष्टम् आत्मा अकर्ता वर्तते। कुत्र अत्र अप्रमेय इत्यत्र अस्माभिः उक्तं कथम् आत्मा आत्मना आत्मानं पश्यति इति उदाहरणमेकं स्वीकृत्य तत्र उक्तं तथा न भवति। यतः आत्मनि कर्तृत्वं वा कर्मत्वं वा भवितुं नार्हति, अथवा एकत्र एव कर्मत्वं वा कर्तृत्वं वा न भवति। यतः कर्तृकर्मविरोधः भवति तत्सर्वं दृष्टं। पुनः अस्मिन् श्लोके स्पष्टम् उक्तम् आत्मा कर्ता अपि न भवति, कर्म अपि न भवति, अथवा भोक्ता अपि न भवति इति तत्र उच्यते, साक्षादेव उच्यते। ओके, अत्र प्रश्नः भवति अत्र कर्ता कः भोक्ता कः, अथवा कः कर्ता भवति कः भोक्ता भवति इति अस्माभिः ज्ञातव्यम्। स कर्ता नाम यः कर्म करोति सः कर्ता। एतत् सरलः अर्थः एव। So one who performs some duty, he is actually called as karta. So यदा कश्चन कर्ता किमपि कर्म करोति चेत् तत्र कर्मणः फलं भवति। अत्र कर्मणः फलं शास्त्रे द्विधम् उक्तम्। एकं तु दृष्टं फलम्, अपरं तु अदृष्टं फलम्। सो यत्किमपि कर्म वा कार्यं वा भवतु, अत्र कर्म इत्यनेन वस्तुतः वैदिककर्म इत्येव न, लौकिककर्म अपि तत्र गृह्यते। अतः यत्किमपि कार्यं वा कर्म वा भवतु, तेन कर्मकरणेन तत्र फलं किञ्चित् सिद्ध्यति। तत् फलं तु दृष्टं स्यात् अदृष्टं स्यात्। एकम् उदाहरणं स्वीकृत्य पश्यामः। भिक्षुकाय वयं किञ्चित् धनं दद्मः इति चिन्तयामः। अत्र दानक्रिया भवति। अत्र दानक्रियायाः किञ्चित् फलं भवति। अत्र किं फलं भवति? प्रायशः भिक्षुकस्य उदरपूरणं वा अथवा अस्मासु तृप्तिः वा भवति। तद् दृष्टं फलं भवति। यतः तत् साक्षात् अनुभूयते, मया वा अथवा भिक्षुकेन वा तद् साक्षात् अनुभूयते। अत्र भिक्षुकस्य उदरपूरणं तु साक्षात् भिक्षुकेन अनुभूयते एव। तद् दृष्टं फलं भवति। अदृष्टं फलं नाम यत् साक्षात् न अनुभूयते, परन्तु तस्य फलम् अग्रे भविष्यति। उदाहरणम् अत्र भिक्षुकाय यद् धनम् अथवा यद् अन्नं दीयते, तद् दानकरणेन तत्र पुण्यं जायते। तत् पुण्यम् इति फलं तु अदृष्टं फलं भवति। अवगम्यते मन्ये। सो दृष्टं फलं तु साक्षात् यद् अनुभूयते तद् दृष्टं फलम्।
यद् न अनुभूयते परन्तु तदपि फलं भवति, तस्य कर्मणः फलं भवति चेत् तद् अदृष्टम्। अत्र अस्मिन् उदाहरणे पुण्यम् इत्येतत्तु अदृष्टं फलं भवति। तथा अन्यद् उदाहरणं स्वीकुर्मः चेत् यदि चोरकार्यं भवति, कश्चन चोरः धनं चोरयति इति चिन्तयामः। अत्र चोरकर्मणा तत्रापि फलद्वयं भवति, दृष्टम् अदृष्टम् इति। दृष्टं फलं किम्? तत्र चोरस्य लाभः अथवा वस्तुलाभः भवति, यस्मात् तद् धनं चोरितं वर्तते, पुनः तस्य दुःखं वा तत् सर्वं दृष्टं फलं भवति। अदृष्टं फलं किं? तत्र अदृष्टं फलं तु तत्र पापम् इति। तत्र पापम् अदृष्टं फलम्। अत्र भिक्षकदाने तत्र पुण्यम् इति अदृष्टं फलं। सो एवं यद्यपि दृष्टं फलं भिन्नं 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 भवति, तथापि अदृष्टं फलम् एतद् द्वयमेव भवितुम् अर्हति वस्तुतः। पुण्यं वा पापं वा भवति, तद् वस्तुतः अदृष्टं फलम् इति उच्यते। अत्र अदृष्टं फलं सर्वदा यत्किमपि फलं भवतु, तस्य फलस्य भोक्ता अवश्यं भवेत्। उदाहरणम् अत्र वस्त्रदानेन वा अन्नदानेन वा तत्र आनन्दः वा उदरपूर्णं वा जायते, तस्य फलस्य भोक्ता तु अवश्यं भवति। अत्र भोक्ता कः? अत्र अत्र तृप्तिः यत्र भवति, दायकस्य तृप्तिः भवति, अतः दायके तृप्तिः भवति, अतः दायकः तत्र तस्य दृष्टफलस्य भोक्ता भवति। पुनः भिक्षुकस्य उदरपूर्णं भवति, अतः पुनः भिक्षुकः तत्र उदरपूर्णफलस्य पुनः भोक्ता भवति। तथैव तत्र यद् अदृष्टं फलं जातं, पुण्यं, तस्य भोक्ता कः इति पृच्छामः चेत्, तस्य कर्मणः कर्ता यः अस्ति स एव कर्ता तस्य फलस्य, तस्य अदृष्टफलस्य भोक्ता भवति, न अन्यः कश्चन। एतद् अवगम्यते। अत्र दायकः यः अस्ति, दायकः एव तत् कर्म कृतवान्, तेन अदृष्टं फलं पुण्यं जातं। तत् पुण्यं तस्य पुण्यस्य भोक्ता अधुना कः? तस्य कर्मणः कर्ता एव तस्य अदृष्टफलस्य भोक्ता भवति, अतः अत्र दायकः एव भोक्ता अपि भवति। सो अदृष्टफलस्य भोक्ता दायकः, पुनः तस्य कर्मणः कर्ता अपि दायकः एव। तथा तत्र चोरं स्वीकुर्मः चेत् तत्रापि तदेव विधानं भवति। तत्रापि दृष्टं फलं किं भवति? दृष्टं फलं तु कुत्रापि भवितुम् अर्हति। अत्र दृष्टं फलं कस्यचित् शोकः भवति, दुःखं भवति, तदपि दृष्टं फलम् अन्यस्मिन् भवति। तत्र पुनः वस्तुलाभः भवति चोरस्य, अतः चोरः तत्र भोक्ता भवति। पुनः दुःखफलस्य भोक्ता तु तत्र अधुना तत्र तु यस्मात् चोरितं सः भोक्ता भवति तत्र। परन्तु अदृष्टं फलं यदस्ति, पापम् इति जायते, अदृष्टं फलं तत्र चोरकार्ये, तद् अदृष्टं फलं तु चोरकार्यस्य कर्तारम् एव याति। इत्युक्ते अत्र चोरकार्यस्य कर्ता कः? चोरः एव, अतः चोरस्य एव तद् पापफलमपि भवति। अतः सर्वदा दृष्टं फलं कस्यचित् भवितुम् अर्हति, परन्तु अदृष्टं फलं यदस्ति, पापं वा पुण्यं वा, तत्तु अवश्यं कर्मणः कर्तारमेव याति इति अवगन्तव्यम्। अतः यदि अत्र कर्ता इति वदामः चेत् शास्त्रे वस्तुतः यः कर्म करोति सः कर्ता, पुनः कर्मणः फलम् अदृष्टं फलं यः अनुभवति सः भोक्ता। वस्तुतः कर्ता भोक्ता च समानः एव भवति सर्वदा। अतः अत्र पश्यामः चेत् अयं न हन्ति इत्यनेन अयम् आत्मा न करोति, अत्र न किमपि कार्यं करोति अथवा किमपि कर्म न करोति अयमात्मा इति उच्यते। अतः अयमात्मा अकर्ता अस्ति। यदि कार्यं किमपि न करोति तर्हि तस्य कर्मणः फलमपि न जायते। कर्म नाम फलं नाम तत्र पुण्यं वा पापं वा न जायते। यदि पुण्यं न जायते, पापं न जायते, तर्हि यदि फलमेव नास्ति तर्हि तस्य तादृशस्य फलस्य भोक्ता कथं भवेत्? अतः अयमात्मा भोक्ता अपि नास्ति।
अत्र प्रसिद्धम् एकम् उदाहरणं दीयते। अत्र बहूनि कर्माणि क्रियन्ते, तत्र प्रति कर्म अपि तत्र अदृष्टं फलं जायते, पुण्यं वा पापं वा। तत् अदृष्टं फलं सर्वदा साक्षात् तद् कर्मकर्तारमेव याति इति उच्यते। तत् कथं याति, अत्र उदाहरणं किं दीयते, अत्र सहस्रे धेनुषु यथा वत्सः साक्षात् मातरं धेनुं प्रति गच्छति, तथा अदृष्टं फलं पुण्यं वा पापं वा साक्षात् बहुषु कर्तृषु साक्षात् कर्तारं प्रति तत् फलं गच्छति इति अत्र उच्यते। सावगतम् इति मन्ये। So as a calf correctly identifies its mother and go and join and have milk, the same way, even though there are many kartas are there, and the phalam which is generated, punyam or papam, it will directly go and associate with the right karta. That is what the tatparyam is. अत्र एतत् कार्यं केन क्रियते इति पृच्छामः चेत् अत्र कः एतस्य योजनं करोति? So who actually identifies, okay, this papam belongs to this karta, this punyam belongs to this karta? That is done by the Ishvara. So Ishvarena idam karyam व्यवस्थापितं भवति, ईश्वरेण तद् पालितं भवति इति ज्ञातव्यम्। अत्र पुनः प्रश्नः स्यात्, अत्र ईश्वरः आत्मा ब्रह्म तत्सर्वं समम् इति वयं वदामः, तर्हि तत्र ईश्वरस्यापि अकर्तृत्वमेव स्यात्। तर्हि ईश्वरः यदि अकर्ता भवति चेत् तर्हि सः कथम् एतत् कार्यं कर्तुं शक्नुयात् इति पृच्छामः चेत् तस्य उत्तरम् अग्रिम अध्यायेषु तस्य उत्तरं भविष्यति। सो अधुना किं ज्ञातव्यम्? कर्ता किञ्चित् कार्यं करोति, कर्म करोति, तस्य फलं भवति, तस्य फलं तु तस्य फलस्य भोक्ता तु स कर्ता एव तस्य फलस्य भोक्ता अपि भवति इति ज्ञातव्यम्। अत्र आत्मा अकर्ता वर्तते, अतः फलं किमपि न जायते, अतः तस्य भोक्ता अपि न भवति, अतः वस्तुतः आत्मा भोक्ता अपि नास्ति, अतः आत्मा अकर्ता अभोक्ता इति तत्र तात्पर्यम्। Yeah, that is all for today. Thank you all for watching this video online. If you have any questions or feedback, you can post them in the comment section below. If you like this video, please like and share this video with others. धन्यवादः। वयं पुनः मिलिष्यामः।